श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे षोडशः सर्गः। प्रशस्यतु प्रशस्तव्याम् सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो भवत् समुहूर्तमिव ध्यात्वा बाष्पपर्याकुले क्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञ लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्ताम् तुल्याभिजनलक्षणाम् राघवोर्हति वैदेहीम् तञ्चेयमसि ते क्षणाम् ताम् दृष्ट्वा नवहेमाभाम् लोककान्तामिव श्रियाम् जगाम मनसा रामम् वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्याः हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः 14 सहस्राणि रक्षसाम् भीमकर्मणाम् निहतानि जनस्थाने शरैरग्निशिखोपमैः खरश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजाः रामेण विदितात्मना ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम् सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता यदि रामः समुद्रान्ताम् मेदिनीं परिवर्तयेत् अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं साधर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढं व्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः विक्रान्त
कार्यशीलस्य संयुगेष्वनिवर्तिनः सृषा दशरथस्येषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं साधयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम् सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता या परां भजते प्रीतिं वनेऽपि भवने यथा सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनामेताम् अनर्थानामभागिनी इमां तु शीलसम्पन्नाम् द्रष्टुमिर्हति राघवः रावणेन प्रमथिताम् प्रपामिव पिपासितः अस्या नूनं पुनर्लाभात् राघवः प्रीतिमेष्यति राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनीम् कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यः नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनम् राममेवानुपश्यति भर्तानामपरं नार्याः भूषणं भूषणादपि एषा दुरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामः हीनो यदनया प्रभुः धारयत्यात्मनो देहम् न दुःखेनावसीदति इमामसितकेशान्ताम् शतपत्रनिभेक्षणाम् सुखार्हाम् दुःखिताम् दृष्ट्वा ममाभिव्यथितम् मनः क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुतारुणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्य शोकाः हिमव्यपायेन च मन्दरश्मिः अभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थं कपिलन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन् निशसादवृक्षे बलिहरिणा वृषभस्तरस्वी इत्यार्षे
श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षोडशः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तदशः सर्गः। ततः कुमुदषण्डाभः निर्मलो निर्मलं स्वयं प्रजगामनभश्चन्द्रः हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन् सः प्रभया निर्मलप्रभः चन्द्रमारश्मिभिः शीतैः शिशेवे पवनात्मजम् सददर्श ततः सीताम् पूर्णचन्द्रघाननाम् शोकभारैर्विन्यस्ताम् भारैर्नावमिवाम्भसि तदृक्षमाणो वैदेहीम् हनुमान् मारुतात्मजः सददर्शाभिदूरस्थाः राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णाञ्च मस्तकोच्छ्वासनासिकाम् अधिकायोत्तमाङ्गीञ्च तनुदीर्घशिरोधराम् ध्वस्तकेशीम् तथा केशीम् केशकम्बलधारिणीम् लम्बकर्णललाटाञ्च लम्बोदरपयोधराम् लम्बोष्ठीम् चुबुकोष्ठीम् च लम्बास्याम् लम्बजानुपाम् ह्रस्वदीर्घाम् तथा कुब्जाम् विकटाम् वामनाम् तथा कराळाम् भुग्नवक्त्राम् च पिङ्गाक्षीम् विकृतारणाम् विकृताः पिङ्गलाः काळीः क्रोधनाः कलहप्रियाः कालाय समहाशूलः कूटमुद्गरधारिणीः वराहमृगशार्दूलः महिषाय शिवामुखीः गजोष्ट्रहयपादीश्च निघातशिरसोपराः एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः गोकर्णीर्हस्तिकर्णाश्च हरिकर्णीस्तथा पराः अनासा अतिनासाश्च तिर्यङ्नासा विनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनाशिकाः हस्तिपादा महापादाः गोपादाः पादचूडिकाः अतिमात्रशिरोग्रीवाः अतिमात्रकुचोदरीः अतिमात्रास्य नेत्राश्च दीर्घजिह्वानखास्तथा अजामुखीर्हस्तिमुखीः गोमुखी सूकरीमुखीः हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः कराळाधूम्रकेशीश्च राक्षसीर्विकृतारणाः पिबन्ति सततं पानम् सदा मां ससुरा प्रियाः
मांसशोणितदिग्धाङ्गीः मांसशोणितभोजनाः पाददर्शकभिश्रेष्ठः रोमहर्षणदर्शनाः स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिम् तस्याधस्ताच्च ताम् देवीम् राजपुत्रीमनिन्दिताम् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजान् निष्प्रभाम् शोकसन्तप्ताम् मलसङ्कुलमूर्धजाम् क्षीणपुण्याम् च्युताम् भूमौ ताराम् निपतितामिव चारित्रव्यपदेशाढ्याम् भर्तृदर्शनदुर्गताम् भूषणैरुत्तमैर्हीनाम् भर्तृवात्सल्यभूषणाम् राक्षसाधिपसंवृद्धाम् बन्धुभिश्च विनाकृताम् वियूधाम् सिंहसंवृद्धाम् बद्धाम् गजवधूमिव चन्द्ररेखाम् पयोदान्ते शारदाभ्रैरिवावृताम् क्लिष्टरूपामसंस्पर्शात् अयुक्तामिव वल्लकीम् सीताम् भर्तृवशे युक्ताम् अयुक्ताम् राक्षसी वशे अशोकवनिका मध्ये शोकसागरमाप्लुताम् ताभिः परिवृताम् तत्र सङ्ग्रहामिव रोहिणीम् ददर्श हनुमान् देवीम् ललाम् कुसुमितामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणालीपङ्कदिग्धेव विभाति न विभाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीम् संवृताम् मृगशापाक्षीम् ददर्श हनुमान् कपिः ताम् देवीम् दीनवदनाम् अदीनाम् भर्तृतेजसा रक्षिताम् स्वेन शीलेन सीतामसितलोचनाम् ताम् दृष्ट्वा हनुमान् सीताम् मृगशापनिभेक्षणाम् मृगकन्यामिव त्रस्ताम् वीक्षमाणाम् समन्ततः दहन्तीमिव निःश्वासैः वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानाम् दुःखस्योर्निगोत्थिताम् ताम् क्षमाम् सुविभक्ताङ्गीम् वीणाभरणशोभिनीम् प्रहर्षमतुलम् लेभे मारुतिः प्रेक्ष्य मैथिलीम् हर्षजानि च सोऽश्रूणि तान् दृष्ट्वा मदिरेक्षणाम् मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टः हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तदशः सर्गः। अथ श्रीमद्
श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 18 सर्गः तथा विप्रेक्षमाणस्य वनं पुष्पितपादपम् विचिन्वतश्च वैदेहीम् किञ्चिच्छेषानिशा भवत् षडङ्गवेदविदुषाम् क्रतुप्रवरयाजिनाम् शुश्रावब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम् अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः विबुध्यतु यथा कालम् राक्षसेन्द्रः प्रतापवान् स्रस्तमाल्याम्बरधरः वैदेहीमन्वचिन्तयत् भृशन्नियुक्तस्तस्याञ्च मलनेन मदोत्कटः न सतम् राक्षसः कामम् शशाकात्मनिगूहितुम् सर्वाभरणैर्युक्तः बिभ्रच्छ्रियमनुत्तमाम् ताम् नगैर्बहुभिर्जुष्टाम् सर्वपुष्पफलोपगैः वृताम् पुष्करिणीभिश्च नानापुष्पोपशोभिताम् सदा मदैश्च विहगैः विचित्राम् परमाद्भुताम् ईहामृगैश्च विविधैः जुष्टाम् दृष्टिमनोहरैः वीथीः सम्प्रेक्षमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत्सन्ततद्रुमाम् अङ्गनाशतमात्रम् तु तम् व्रजन्तमनुव्रजत् महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः दीपिकाः काञ्चनीः काश्चित् जगुस्तत्र योषितः वालव्यजनहस्ताश्च तालवृन्दानि चापराः काञ्चनैरपि भृङ्गारैः जगृः सलिलमग्रतः मण्डलाग्रान् वृषीन् चैव गृह्यान्याः पृष्ठतो ययुः काचित् रत्नमयीम् स्थालीम् पूर्णाम् मानस्य भामी दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशम् छत्रम् पूर्णशशिप्रभम् सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ निद्रामदपरीताक्ष्यः रावणस्योत्तमा स्त्रियः अनुजग्मुः पतिम् वीरम् घनम् विद्युल्लता इव व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा भूर्णन्योमदशेषेण निद्रया च शुभाननाः खेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः
गुणैर्वृतपतिम् नार्यो मदिरलोचनाः बहुमानाश्च कामाश्च प्रिया भार्यास्तमन्वयुः स च कामपराधीनः पतिस्तासाम् महाबलः सीतासक्तमनामन्दः मदाञ्चितगतिर्बभौ ततः काञ्चीनिनादम् च नूपुराणाम् च निस्वनम् शुश्राव परमस्त्रीणाम् स कविर्मारुतात्मजः तञ्चाप्रतिमकर्माणम् अचिन्त्य बलपौरुषम् द्वारदेशमनुप्राप्तम् ददर्श हनुमान् कविः दीपिकाभिरनेकाभिः समन्तादवभासितम् गन्धतैलावसिक्ताभिः ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तम् जिह्मताम् प्रजयेक्षणम् समक्षमिव कन्दर्पम् अपविद्धशरासनम् महिलावृतफेनाभम् अरजो वस्त्रमुत्तमम् सलीलमनुकर्षन्तम् विमुक्तम् सक्तमङ्गले तम् पत्रविटपेलीनः पत्रपुष्पघनावृतः समीपमिव सङ्क्रान्तम् निध्यातुमुपचक्रमे अवेक्षमाणस्तु ततः ददर्श कपिकुञ्जरः रूपयौवनसम्पन्नाः रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः तन्मृगद्विजसङ्घुष्टम् प्रविष्टः प्रमदावनम् शीवो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः परमनारीभिः ताराभिरिव चन्द्रमाः तम् ददर्श महातेजाः तेजोवन्तम् महाकविः रावणोऽयम् महाबाहुः इति सञ्चिन्त्य वानरः स्वप्लुतो महातेजाः हनुमान् मारुतात्मजः सतथाप्युग्रतेजाः सन् निर्धूतस्तस्य तेजसा पत्रगुल्यान्तरे सक्तः हनुमान् संवृतोऽभवत् सतामसितकेशान्ताम् शुश्रोणीम् संहतस्तनीम् दिदृक्षुरसितापाङ्गाम् उपावर्तत रावणः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 18 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 19 सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नम् भूषणोत्तमभूषितम् ततो दृष्ट्वैव
चैव वैदेही रावणं राक्षसाधिपम् प्रावे पतवरारोह प्रवाते कदली यथा आच्छाद्योदरमूरुभ्याम् बाहुभ्याम् च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीम् रक्षिताम् राक्षसी गणैः ददर्श सीताम् दुःखार्ताम् नामम् सन्नामिवार्णवे असंवृतायामासीनाम् धरण्याम् संशितव्रताम् छिन्नाम् प्रपतिताम् भूमौ शाखामिव वनस्पतेः मलमण्डनचित्राङ्गी मण्डनार्हाममण्डिताम् मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपम् राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहय संयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीम् रुदतीमेकाम् ध्यानशोकपरायणाम् दुःखस्यान्तमपश्यन्तीम् रामाम् राममनुव्रताम् वेष्टमाणाम् तथाविष्टाम् पन्नगेन्द्रवधूमिव धूप्यमानाम् ग्रहेणेव रोहिणीम् धूमकेतुना वृत्तशीलकुले जाताम् आचारवति धार्मिके पुनः संस्कारमापन्नाम् जातामिव च दुष्कुले अभूतेनापवादेन कीर्तिम् निपतितामिव आम्नायानामयोगेन विद्याम् प्रशिथिलामिव सन्नामिव महाकीर्तिम् श्रद्धामिव विमानिताम् पूजामिव परीक्षीणाम् आशाम् प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञाम् प्रतिहतामिव दीप्तामिव दिशङ्काले पूजामपहृतामिव पत्नीमिव विध्वस्ताम् हतशूराम् शमूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामिवापगाम् वेदीमिव परामृष्टाम् शान्तामग्निशिखामिव पौर्णमासीमिव निशाम् राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलाम् वित्रासितविहङ्गमाम् हस्तिहस्तपरामृष्टाम् आकुलाम् पद्मिनीमिव पतिशोकातुराम् शुष्काम् नरेम् विश्रामितामिव परया मृजया हीनाम् कृष्णपक्षनिशामिव सुकुमारीम् सुजाताङ्गीम् रत्नगर्भगृहोचिताम् तप्यमानामिवोष्णेन मृणालीमचिरोद्धृताम् गृहीत
ललितामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परिक्षीणां कृशां दीनाम् अल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणां रुदतीमनिन्दिताम् सुभक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीम् प्रलोभयामास वधाय रावणः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे एकोनविंशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे विंशः सर्गः सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैः यदर्शयत रावणः मां दृष्ट्वा नागनासोरु गूहमानास्तनोदरम् अदर्शनमिवात्मानम् भयान्नेतुं त्वमिच्छसि कामयेत्त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसाः कामरूपिणः सर्वतु ते सीते भयं मत्तः समुत्थितम् स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतदकामां तु न त्वां प्रक्ष्यामि मैथिली कामं कामशरीरे मे यथा कामं प्रवर्तताम् देवि नेह भयं कार्यम् मयि विश्वसिः प्रिये प्रणयस्व च तत्त्वेन एवं भूः शोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपयिकानि ते विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च गीतं नृत्यं च वाद्यं च लभ मां प्राप्य मयि
वासिमैवं भूः कुरु गात्रेषु भूषणम् मां प्राप्य हि कथं नु स्याः त्वमनर्हासु विग्रहे इदं ते चारु सञ्जातम् यौवनं यतिवर्तते यदगीतं पुनर्नैति स्रोतः शीघ्रमपामि वा त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेही रूपयौवनशालिनीम् कः पुमानति वर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रम् सीतासु सदृशानने तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते भवमैथिली भार्या मे मोहमेन विसर्जया भक्तीनामुत्तमस्त्रीणाम् आहृतानामितस्ततः सर्वासामेव भद्रन्ते ममाग्रमहिषी भवान् लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिपदो भवेत् पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्नाः मया विवृतितध्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छया क्रियतामद्य प्रतिकर्म तवोत्तमम् सुप्रभाण्यवसज्यन्ताम् तवाङ्गे भूषणानि च साधु पश्यामि ते रूपम् संयुक्तम् प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष्व भोगान् यथा कामम् प्रियभीरुरमस्व च यथेष्वं च प्रयच्छत्वम् पृथिवीं बाधनानि च लभस्व मयि विश्रद्धा दृष्टमाज्ञापयस्व च मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव बुद्धिं ममानुपश्यत्वम् श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चीरवाससा निक्षिप्तविजयो रामः गतश्रीर्वनगोचरः व्रतीस्थण्डिलशायी च शङ्के जीवति वानवा न हि वैदेहि रामस्त्वाम् द्रष्टुं वाप्युपलप्स्यते पुरोबलागैरसितैः मेघैर्ज्योत्स्नामिवावृताम् न चापि मम हस्तात् त्वा
विदुः कीर्तिम् इन्द्रहस्तगतामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुवर्णः पन्नगं यथा इष्टकौशेयवसनाम् तन्वीमप्यनलङ्कृताम् त्वाम् दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः श्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वासाम् ऐश्वर्यम् कुरु जानकी मम व्यसितकेशान्ते त्रैलोक्यप्रवराः श्रियः आस्वाम् परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे शुभ्रो रत्नानि च धनानि च तानि लोकांश्च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यः तेजसा यशसा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयम् प्रदिशामि मेदिनीम् च मयि ललने यथा सुखम् त्वम् त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमितरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहरमया सह भीरुकाननानि इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 20 सर्गः। श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 21 सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनम् प्रत्युवाच शनैर्वचः दुःखार्द्वारुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनोमत्तः स्वजने क्रियताम् मनः न माम् प्रार्थयितुम् युक्तम् सुसिद्धिमिव पापकृत् अकार्यम् न मया कार्यम् एकपत्न्या विगर्हितम् कुलम् सम्प्राप्तया पुण्यम् कुले महति जातया एवमुक्त्वा तु वैदेही रावणम् तं यशस्विनी राक्षसम् भ्रष्टः कृत्वा भूयो वचनमब्रवीत् नाहमौवैरी भार्या परभार्या सती तव साधु धर्ममनेक्षस्व साधु साधु प्रपञ्चर यथा तव तथान्येषाम् द्वारा रक्ष्या निशाचर आत्मानमुपमाम् कृत्वा
दुराचारवर्जिता वचो मिथ्या प्रणीतात्मा पथ्यमुक्तम् विचक्षणैः राक्षसानामभावाय त्वम् वा न प्रतिपद्यसे अकृतात्मानमासाद्य राजानमनये रतम् समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तथेयम् त्वाम् समासाद्य लङ्कारग्नौघसङ्कुला अवराधात्मवैकस्य न चिराद्विनशिष्यति स्वहृदैर्हन्यमानस्य रावणादीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः एवम् त्वाम् पापकर्माणम् वक्ष्यन्ति विकृता जनाः निश्चेरद्वचनम् प्राप्तः रौद्र इत्येव हर्षिताः शक्या लोभयितुम् नाहम् ऐश्वर्येण धनेन वा अनन्या राघवेणाहम् भास्करेण प्रभा यथा उपधाय भुजम् तस्य लोकनाथस्य सत्कृतम् कथम् नामोपधास्यामि भुजमन्यस्य कस्यचित् अहमौपयुगी भार्या तस्यैव वसुधापतेः रतस्नातस्य धीरस्य विद्येव विदितात्मनः साधु रावणरामेण माम् समानय दुःखिताम् ममेवाशितया सार्धम् करेण्येव गजाधिपम् मित्रमौपयिकम् कर्तुम् रामस्थानम् परीप्सता वदम् चामिच्छाघोरम् त्वयासौ पुरुषऋषभः विदितस्य हि धर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसारयस्व त्वम् चैनम् शरणागतवत्सलम् माम् चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि एवम् हि ते भवेत् स्वस्ति सम्प्रदाय लघोत्तमे अन्यथा त्वम् हि कुर्वाणः वधम् प्राप्स्यसि रावण वज्रयेद्वज्रमुत्सृष्टम् वज्रयेदन्तकश्चिरम् तद्विदम् तु न संक्रुद्धः लोकनाथः स राघवः रामस्य धनुषः शब्दम् श्रोष्यसि समम् महास्वनम् शरक्रतुविशिष्टस्य निर्घोषमशनेरिव इह शीघ्रम् सुपर्वाणः ज्वलितास्य इवोदगाः इषवो निपदिश्यन्ति रामलक्ष्मणलक्षणाः रक्षांसि परिनिघ्नन्तः कुर्यामस्याम् समन्ततः असम्पादम् करिष्यन्ति वदन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान् अपनेष्यति माम् भक्त त्वस्य शीघ्रमरिन्दमः असुरेभ्यः श्रियम् दीप्ताम् विष्णुस्त्रिभिर्वक्रमैः जनस्थाने हतस्थाने निहत
ते रक्षसाम् बले अशक्तेन त्वया रक्षः कृतमेतदसाधु वै आश्रमन्तु तयोः शून्यम् प्रविश्य नरसिंहयोः गोचरम् गतयोर्भ्रात्रोः अपनीता त्वया धमा न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यम् सन्दर्शने स्थातुम् शुनाशार्दूलयोरिव तस्य देविग्रहेताभ्याम् युगग्रहणमस्थिरम् रुद्रस्येवेन्द्रबाहुभ्याम् बाहोरेकस्य निग्रहः क्षिप्रम् तव सनाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादाश्रेषैः गिरिम् कुबेरस्य गतोपधाय वा सभाङ्गतो वा वरुणस्य राज्ञः असंशयम् दाशरथेर्न मोक्ष्यसे महाद्रुमकालः दोषेरिव इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 11 सर्गः अथ श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 12 सर्गः सीताया वचनम् श्रुत्वा परुषम् राक्षसाधिपः प्रत्युवाच ततः सीताम् विप्रियम् प्रियदर्शनाम् यथा यथा सान्त्वयिता पश्य श्रीराम् तथा तथा यथा यथा प्रियम् वक्ता परिभूतस्तथा तथा सन्नियच्छति मे क्रोधम् त्वयि कामः समुत्थितः भवतो मार्गमासाद्य हयानिव सुसारथिः वामः कामो मनुष्याणाम् यस्मिन् किल निबध्यते जने तस्मिन् स्वनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान्न त्वाम् घातयामि वरानने वधार्हामवमानार्हाम् मिथ्याम् प्रव्रजिते रताम् परुषाणि वाक्यानि यानि यानि प्रहीषिमान् तेषु तेषु वधो युक्तः नव मैथिलिदारुणः एवमुक्त्वा तु वैदेहीम् रावणो राक्षसाधिपः क्रोधसम्भ्रम्भसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितौ यौ मे यो वधिस्ते मया कृतः ततः शयनमारोह मम त्वम् वरवर्णिनि ऊर्ध्वन्द्वाभ्याम् तु मासाभ्याम् भर्तारम् मामनिच्छतीम् मम त्वाम् प्रातराशार्थम् आरभन्ते महानसे ताम् गर्ज्यमानाम् सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीम् देवगन्धर्वकन्यास्ताः विषेदुर्विकृते क्षणाः ओष्ठप्रकारैरबलाः वक्त्रनेत्रैस्तथा पराः सीतामाश्वासयामासुः तर्जितान्तेन रक्षसा ताभिराश्वासिता सीता रावणम् राक्षसाधिपम् उवाचात्महितम् वाक्यम् वृत्तशौर्येर्यगर्वितम् नूनम् न ते जनः कश्चित् अस्ति निःश्रेयसे स्थितः
निवारयति यो न त्वाम् कर्मणो साद्विगर्हितात् माम् हि धर्मात्मनः पत्नीम् शचीमिव शचीमतेः तदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसा विदः राक्षसाधमरामस्य भार्याममिततेजसः उक्तवानसि यच्छापम् क्वगतस्तस्य मोक्ष्यसे यथा दृप्तश्च मातङ्गः शशश्चसहितो वने तथा द्विरदभद्रामः त्वम् नीचशशवः स्मृतः सर्वमिक्षागुणादम् वै क्षिपन्निह न लज्जसे चक्षुषोर्विषयम् तस्य न तावदुपगच्छसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मात् मामनार्यनिरीक्षतः तस्य धर्मात्मनः पत्नीम् स्नुषाम् दशरथस्य च कथम् व्याहरतो माम् ते न जिह्वा व्यवशीर्यते असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वाम् कुर्विदशग्रीव भस्म भस्मार्हतेजसा नापहर्तुमहम् शक्या तस्य रामस्य धीमतः विधिस्तव वधार्थाय विहितो नात्र संशयः शूरेण धनदभ्रात्र बलैः समुदितेन च अपोह्य रामम् कस्माद्धि दारचौर्यम् त्वया कृतम् सीताया वचनम् श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्काशः महाभुजशिरोधरः सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटप्रांशुः चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरः स्तब्धाङ्गदविभूषणः शोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्धेन भुजगेनैव मन्दरः ताभ्याम् सपरिपूर्णाभ्याम् भुजाभ्याम् राक्षसेश्वरः शुशुभेदलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्याम् कुण्डलाभ्याम् विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमः वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमः भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीम् कोपसंरक्तलोचनः उवाच रावणः सीताम् भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नम् अर्थहीनमनुव्रते नाशयाम्यहमद्यत्वाम् सूर्यः सन्ध्यामिवौजसा इत्युक्त्वा मैथिलीम् राजा रावणः शत्रुरावणः सन्दिदेशततः सर्वाः राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाम् च कर्णप्रवरणाम् तथा
गोकर्णीम् हस्तिकर्णीम् च लम्बकर्णीमकर्णिकाम् हस्तिपाद्यश्वपाद्यौ च गोपादीम् पादचूलिकाम् एकाक्षीमेकपादीम् च मृदुपादामपादिकाम् अधिमात्रशिरोग्रीवाम् अधिमात्रमुचोदरीम् अधिमात्रास्य नेत्राम् च दीर्घजिह्वामजिह्विकाम् अनासिकाम् सिंहमुखीम् गोमुखीम् सूकरीमुखीम् यथा मद्वशगा सीता क्षिप्रम् भवति जानकी तथा कुरुत राक्षस्यः सर्वाः क्षिप्रम् समेत्य च प्रतिलोमानुलोमैश्च सावधानादिभेदनैः आवर्जयत वैदेहीम् दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीम् पर्यतर्जयत् उपगम्य ततः क्षिप्रम् राक्षसी धान्यवादिनी परिष्वज्य दशग्रीवम् इदम् वचनमब्रवीत् मया क्रीड महाराज सीतया किम् तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्या महाराज सदिव्यान् भोगसत्तमान् विदधात्यमरश्रेष्ठः तव बाहुबलार्जितान् अकामाम् कामयानस्य शरीरमुपतप्यते इच्छन्तीम् कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्य समुक्षिप्तस्ततो बली प्रहसन्मेघसङ्काशः राक्षसः सन्न्यवर्तत प्रस्थितस्य दशग्रीवः कम्पयन्निव मेदिनीम् ज्वलद्भास्करवर्णाभम् प्रनिवेश निवेशनम् देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवम् विजुषुषम् गृहोत्तमम् समैथिलीम् धर्मपरामवस्थिताम् प्रलेपमानाम् परिभत्स्य रावणः विहाय सीताम् वदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 12 सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 13 सर्गः इत्युक्त्वा मैथिलीम् राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वाः राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरङ्गते राक्षस्यो भीमरूपास्ताः सीताम् समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्य क्रोधमूर्च्छिताः परम् परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः
दशग्रीवस्य भार्या त्वम् सीतेन बहुमन्यसे ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधताम् राक्षी सीताम् करतलोदरीम् प्रजापतीनाम् षण्णाम् तु चतुर्थोऽयः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्तस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः तस्य त्वम् राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तम् चारु सर्वाङ्गी वाक्यम् किन्नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपात् मार्जारसदृशे क्षणा येन देवास्त्रयस्त्रिंशत् देवराजश्च निर्जिताः तस्य त्वम् राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता भर्त्सयन्ती तदा घोरम् इदम् वचनमब्रवीत् वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वम् किम् न लप्स्यसे प्रियाम् बहुमताम् भार्याम् त्यक्त्वा राजा महाबलः सर्वासाम् च महाभागाम् त्वामुपैष्यति रावणः समृद्धम् श्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरम् समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वम् नेच्छसे धमे ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वादिस्मायतामाङ्गे किम् त्वम् तस्य न तिष्ठसि पुष्पवृष्टिम् च तनवः मुमुचर्यस्य वैभयात् शैलाश्च शुभ्रोः पानीयम् जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनी किम् त्वम् न कुरुषे बुद्धिम् भार्यार्थे रावणस्य हि साधु ते तत्त्वतो देवी कथितम् साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रयोविंशः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे
चतुर्विंशः सर्गः ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषम् परुषानार्यः ऊजुस्ताम् वाक्यमप्रियम् किम् त्वमन्तः पुरे सीते सर्वभूतमनोहरे महार्घशयनोपेते न वासमनुमन्यसे मानुषी मानुषस्यैव भार्या त्वम् बहुमन्यसे प्रत्याहारमनोरामात् न त्वम् जातु भविष्यसि त्रैलोक्यवसुभोक्तारम् रावणम् राक्षसेश्वरम् भर्तारमुपसङ्गम्य विहरस्व यथा सुखम् मानुषी मानुषम् तन्तु राममिच्छसि शोभने राज्याद्भ्रष्टमसिद्धार्थम् विक्लवम् त्वमनिन्दिते राक्षसीनाम् वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदम् वचनमब्रवीत् यदिदम् लोकविद्दिष्टम् उदाहरणसङ्गताः नैतन्मनसि वाक्यम् मे किल्बिषम् प्रतिभाति वः न मानुषी राक्षसस्य भार्या भवितुमर्हति कामम् खादत माम् सर्वाः न करिष्यामि वो वचः लीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तम् नित्यमनुरक्तास्मि यथा सूर्यम् सुवत्सला यथा शची महाभागा शक्रम् समुपतिष्ठति अरुन्धती वसिष्ठम् च रोहिणी शशिनम् यथा लोपामुद्रा यथागस्त्यम् सुकन्याच्यवनम् यथा सावित्री सत्यवन्तम् च कपिलम् श्रीमती यथा सौदा सम्मदयन्तीव केशिनी सनरम् यथा नैषदम् दमयन्तीव भैली परिमनुव्रता तथा विश्वाकुवरम् रामम् प्रतिमनुव्रता सीताया वचनम् श्रुत्वा राक्षस्य क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैः वाक्यै रावणचोदिताः अवनीयस्य निर्वाक्यः हनुमान् शिंशुपाद्रुमे सीताम् सञ्जर्जयन्ती साः राक्षसीरशृणोत्कभिः तामभिक्रम्य संक्रुद्धा देवमानाम् समन्ततः भृशम् सन्निहुर्यैतान् प्रलम्बान् दशरक्षतान् ऊरुश्च परमक्रुद्धाः प्रगृह्यासु परश्वतान् नेयमर्हति भर्तारम् रावणम् राक्षसाधिपम् सम्भ्रमयमानाभिमाभिः राक्षसीभिर्वरानन साश्वमुपमार्जन्ति शिंशुपाम् नामुपागमत् ततस्ताम् शिंशुपाम् सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता ताम् वृषाम् दीनवदनाम् मलिनाम्बरधारिणीम् भर्त्सयाम् चक्रिरे सीताम् राक्षस्याम् समन्ततः
ततस्ताम् विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराळानिर्नतोदरी सीते पर्याप्तमेतावत् भर्तुस्नेहो निदर्शितः सर्वत्राधिकृतम् भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममाविदुवचः पथ्यम् ब्रुवन्त्याः कुरु मैथिली रावणम् भज भर्तारम् भर्तारम् सर्वरक्षसा विक्रान्तम् रूपवन्तम् च सुरेशमिव वासवम् दक्षिणम् त्यागशीलम् च सर्वस्य प्रियदर्शनम् मानुषम् कृपणम् रामम् त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषाम् लोकानामीश्वरी भव अग्नेय स्वाहा यथा देवी शचीरेन्द्रस्य शोभने किन्ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तम् च मे वाक्यम् यदि त्वम् न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वाम् भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीता मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशाम् मृदुत्वाच्च सोढानि तव मैथिली न च नः कुरुषे वाक्यम् हिरम् कालपुरःसरम् आनीतासि समुद्रस्य पारमन्यैर्दुरासदम् रावणान्तःपुरम् घोरम् प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धाम् अस्माभिस्तु सुरक्षिताम् न त्वाम् शक्तः परित्रातुम् अपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनम् मम मैथिली अलमश्रुप्रपातेन त्यज शोकमनर्थकम् भज प्रीतिम् प्रहर्षम् च दैताम् नित्यदैन्यताम् सीते राक्षसराजेन सह क्रीडयथा सुखम् जानासि यथा भीरु स्त्रीणाम् यौवनमध्रुवम् यावन्न ते विधिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वम् व्यतिरेक्षणे स्त्रीसहस्राणि ते सप्त वशे स्थास्यन्ति सुन्दरी रावणम् भज भर्तारम् भर्तारम् सर्वरक्षसाम् उत्पाट्यवादे हृदयम् भक्षयिष्यामि मैथिली यदि मे व्याहृतम् वाक्यम् न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्च्छिता भ्रामयन्ती महत्शूलम् इदम् वचनमब्रवीत् इमाम् हरिणशोराक्षीम्
रासोत्कम्पिपयोधराम् रावणेन हृदाम् दृष्ट्वा दोहृदो मे महानभूत् यदृक्ष्वीहमतोत्पीडम् हृदयम् च सबन्धनम् आन्त्राण्यपि तथा शीर्षम् खादेयमिति मे मतिः ततस्तु प्रघसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्यादृशंसायाः पीडयामकिमास्यते निवेद्यताम् ततो राज्ञे मानुषी सामृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखे नाम राक्षसी वाक्यमब्रवीत् विशस्येवान् ततः सर्वाः समान् कुरुत पीलुकान् विभजाम ततः सर्वाः विवादो मे न रोचते पेयमानीयताम् क्षिप्रम् लेख्यमुच्चावचम् बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजराम् मुख्याय दुर्गम् हि तदेव मम रोचते सुराचानीयताम् क्षिप्रम् सर्वशोकविनाशिनी मानुषम् माम् समास्वाद्य नृत्यामोदनिकुम्भिलाम् एवम् सम्भत्स्यमाना सा सीता सुरसुतोपमा राक्षसीभिः सुघोराभिः धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पंचविंशः सर्गः तथा तासाम् वदन्तीनाम् परुषम् दारुणम् बहु राक्षसीनामसौम्यानाम् रुरोधजनकात्मजा एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामम् खादत माम् सर्वा न करिष्यामि तो वचः सा राक्षसी मध्यगता सीता सुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन च तर्जिता स्वेपते स्माधिकम् सीता विशन्तीवाङ्गमात्मनः वने यूथ परिभ्रष्टा मृगीकोकैरिवार्दिता सात्वशोकस्य विपुलाम् शाखामालम्ब्य पुष्पिता चिन्तयामास शोकेन भर्तारम् भग्नमानसा सा स्नापयन्ती विपुलौ स्वरौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनाम् भयत्रस्ता
विवर्णवदनाभवत् तस्याः सा दीर्घविपुला वेपन्त्यासीतया तदा ददृशे कम्पिनी वीणी व्यालीव परिसर्पति सा निःश्वसन्ती दुःखार्ता शोकोपहत चेतना आर्ता व्यसुजदश्रूणि मैथिली विललापः हारावेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वश्रुमम कौसल्ये हा सुमित्रेति भामिनी लोकप्रवादः सत्योऽयम् पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यत्राहमेवम् क्रूराभिः राक्षसीभिर्हार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यनाभवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता भर्तारम् तमपश्यन्ति राक्षसी वशमागता सीदामि खलु शोकेन कुलम् तोयहतम् यथा तम् पद्मदलपत्राक्षम् सिंहविक्रान्तगामिनम् धन्याः पश्यन्ति मे नाथम् कृतज्ञम् प्रियवादिनम् सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णम् विषमास्वाद्य दुर्लभम् मम जीवितम् कीदृशम् तु मया पापम् पुरा जन्मान्तरे कृतम् येनेदम् प्राप्यते दुःखम् मया घोरम् सुदारुणम् जीवितम् त्यक्तुमिच्छामि शोकेन महता वृता राक्षसीभिश्च रक्ष्यन्ता रामो नासाद्यते मया धिगस्तु खलु मानुष्यम् धिगस्तु परवश्यता न शक्यम् यत्परित्यक्तुम् आत्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चविंशः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षड्विंशः सर्गः प्रसक्ताश्रुमघेत्येवम् ब्रुवन्ति जनकात्मजा अधो मुखमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेन भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ति महीतले राघवस्य प्रमत्तस्य राक्षसा कामरूपिणा रावणेन प्रमथ्याहम् आनीताक्रोशति बलात् राक्षसी वशमापन्ना भत्स्यमाना सुदारुणम् चिन्तयन्ति सुदुःखार्ता नाहम् जीवितुमुत्सहे न हि मे जीवितैरर्थः नैवार्थैर्न च भूषणैः
वसन्त्या राक्षसी मध्ये विना रामम् महारथम् अश्वसारविदम् नूनम् अथवाप्यजरामरम् हृदयम् मम येनेदम् न दुःखेनावशीर्यते हिङ्मामनार्या वसतीम् याहम् तेन विना कृता मुहूर्तमपि रक्षामि जीवितम् पापजीविता सा च मे जीविते श्रद्धा सुखे वादम् प्रियम् विना भर्तारम् सागरान्तायाः वसुधायाः प्रियम् वदम् भिद्यताम् भक्ष्यताम् वापि शरीरम् विसृजाम्यहम् न चाप्यहम् चिरम् दुःखम् सहेयम् प्रियवर्जिता चरणेनापि सव्येन न स्पृशेयम् निशाचरम् रावणम् किम् पुनरहम् कामयेयम् विगर्हितम् प्रत्याख्यातम् न जानाति नात्मानम् नात्मनः कुलम् योऽनुशंसस्वभावेन माम् प्रार्थयितुमिच्छति छिन्ना भिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता रावणम् नोपदिष्टेयम् किम् प्रलापेन वश्चिरम् ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंशयात् राक्षसानाम् सहस्राणि जनस्थाने 14 येनैकेन निरस्तानि समाम् किम् नाभिपद्यते निरुद्धा रावणेनाहम् अल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणम् हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समाम् किम् नाभिपद्यते कामम् मध्ये समुद्रस्य लङ्केयम् दुष्प्रदर्शना न तु राघवबाणानाम् गतिरोधिगमिष्यते किन्तु तत्कारणम् येन रामो दृढपराक्रमः रक्षसा बहुधाम् भार्याम् इष्टाम् नाभ्यवपद्यते इहस्ताम् माम् न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनम् मर्शयिष्यति हृदेति योऽधिगत्वा माम् राघवाय निवेदयेत् वृद्धराजोऽपि सरणे रावणेन निपातितः कृतम् कर्म महत्तेन माम् तथाभ्यवपद्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयात् वर्तमानाम् स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम् विहनेच्च पुरीम् लङ्काम् शोषयेच्च महोदधिम् रावणस्य च नीचस्य कीर्तिम् नाम च नाशयेत् अतो निहतनाथानाम् राक्षसीनाम् गृहे गृहे
यथाहमेवं रुदति तथा भूयो न संशयः अन्विष्य राक्षसां लङ्कां कुर्यात् रामः स लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टः मुहूर्तमपि जीवति चिता भूमाकुलवथा गृध्रमण्डलसङ्कुला अचिरेण तु लङ्केयम् श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्यादेव मनोरथम् दुष्प्रस्थानोऽयमाख्याति सर्वेषाम् वो विपर्ययम् यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेण तु कालेन भविष्यति हतः प्रभा नूनं लङ्का हते पापे रावणे राक्षसाधमे शोषं यास्यति दुर्धर्षा प्रमदा विधवा यथा पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना नूनं राक्षसकन्यानाम् रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिम् सान्धकारा हतव्योगा हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम शूरः मामोक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने अनेन दुर्शंसेन रावणेनाधमेन मे समयो यस्तु निर्दिष्टः तस्य कालोऽयमागतः अकार्यं येन जानन्ति नैर्ऋताः पापकारिणः अधर्मात्तु महोत्पातः भविष्यति हि साम्प्रतम् नैते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं मां प्रातशासार्थे राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनम् रामं रक्तान्तनयनम् अपश्यन्ति सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवम् पश्येयं पतिना विना नाजानाजीवतीं रामः समां लक्ष्मणपूर्वजः जानन्तौ तो न कुर्यात् नोर्यां हिममार्गणम् नूनं ममैव शोकेन सवीरो लक्ष्मणाग्रजः देवलोकमितो यातः त्यक्त्वा देहं महीतले धन्या देवाः गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथम् रामं राजीवलोचनम् अथवा न हि तस्यार्थः धर्मकामस्य धीमतः मया रामस्य राजर्षेः भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्य पश्यतः
नाशयन्ति कृतघ्नासु न रामो नाशयिष्यति किन्नु मेन गुणाः केचित् किं वा भार्यक्षयो मम याहं सीतामि रामेण हीलामुख्येन भामिनी श्रेयो मे जीवितान् मर्तुम् विहीनाया महात्मनः रामादक्लिष्टचारित्रात् शूरात् शत्रुनिबर्हणात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हि नरश्रेष्ठौ समृद्धौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना जन्मना साधितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युः अस्मिन् दुःखे विवर्तते धन्याः खलु महात्मानः मुनयस्तस्य किल्बिषाः जितात्मानो महाभागाः येषां नस्तप्रिया प्रिये प्रियान्न सम्भवे दुःखम् अप्रियादधिकम् भयम् ताभ्याम् हि ये वियुज्यन्ते नमस्तेषाम् महात्मनाम् साहम् त्यक्ता प्रियेणेह रामेण विदितात्मना प्राणान् स्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 26 सर्गः।